सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन चतुरः जनः मरणात् भीतः भवति स्म। अतः तेन मृत्योः मैत्री सम्पादिता। एकदा सः मृत्युम् अवदत्, मित्रा, प्राणहरणं भवतः कर्तव्यम्, अतः मम प्राणाः न हरणीयः इति भवन्तं वक्तुम् अहं न अर्हामि। मैत्रीकारणतः मम एकं निवेदनं यत् प्राणहरणात् पूर्वं भवता अहं सकृत् स्मारणीयाः। भवतु नाम, एकेन स्मारणेन किम्? त्रिचतुरवारम् एव स्मारणं करिष्यामि इति अवदत् मृत्युः। एतस्मात् सः जनः नितरां सन्तुष्टः। स्वच्छन्दतया जीवनम् अकरोत् सः। वर्षाणि गतानि। अथ कदाचित् मृत्युः तदीयान् प्राणान् अपहर्तुं तस्य पुरतः उपस्थितः। तद्दृष्ट्वा आश्चर्यं प्राप्नुवन् सः जनः अवदत्, भोः, भवता मैत्रीधर्मः विस्मृतः एव। स्मारणं कृत्वा खलु आगन्तव्यमासीत् भवता। एवं हठात् उपस्थितिः न शोभते। तदा मृत्युना उक्तं, मया चतुर्वारं स्मारणसन्देशः प्रेषितः, किन्तु भवता तेषाम् आशयः न अवगतः एव। चतुर्वारं भवता सन्देशः प्रेषितः किम्? अविश्वासार्हम् एतत्। मम सन्देशं प्राप्य अपि तस्य आशयम् अनवगच्छन् भवान् तत्र उपेक्षां दर्शितवान्। मया किं वा कर्तुं शक्येत? मया प्रथमवारं भवतः केशान् श्वेतान् कृत्वा स्मारितुं यत् मत्प्राप्तिः आसन्ना इति। किन्तु भवता तद् उपेक्ष्य वर्णेन केशान् विलिप्य यौवनप्राप्तिस्वप्नः दृष्टः। ततः मया दन्ताः पातिताः। तदवसरे अपि भवता कृत्रिमदन्तान् संयोज्य जिह्वाचापलतृप्त्यै प्रयासः कृतः। नेत्रशक्तेः न्यूनता यदा मया कृता, तदा अपि भवता उपनेत्रद्वारा जगत् द्रष्टुं प्रयासः कृतः। विविधवार्धक्यजन्याः रोगाः यदा मया प्रेषिताः, तदा अपि औषधसेवनादिकं कृतम्। भगवच्चिन्तनं यत् करणीयमासीत्, पुण्यं च यत् सम्पादनीयम् आसीत्, तत् न कृतं भवता। एतत् श्रुत्वा सः जनः लज्जया शिरः अवनमय्य स्थित्वा, कृपया पुनः एकः अवसरः दीयताम्, तदा पुण्यसम्पादनादिकं करिष्यामि इति प्रार्थितवान्। भोः, चतुर्वारं सन्देशे प्रेषिते अपि जागरूकताम् अनाश्रितवते भवते कथं पुनः अन्यः अवसरः दातुं शक्येत? न शक्यमेतत् इति उक्त्वा मृत्युः तस्य प्राणान् अपहृत्य गतवान् एव।